गणपति गुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणाम् ब्रह्मणस्पत आनश्रृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ॐ ॐ साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वप्रचोदयात् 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 ॐ शान्ति शान्ति शान्तिः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् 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 ॐ
त्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृतात् ॐ त्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृतात् ॐ त्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृतात् ॐ शान्ति शान्ति शान्तिः ॐ ह्रीं ह्रां ह्रीं रां विष्णुशक्तये नमः ॐ नमो भगवति विष्णुशक्तिं येनाम् ॐ हर हर नय नय पच पच मध मध उत्सादय उत्सादय दूरे कुरु स्वाहा हिमवन्तं गच्छ जीव सह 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 चन्द्रमण्डलगतोऽसि स्वाहा ॐ ह्रीं ह्रां ह्रीं रां विष्णुशक्तये नमः ॐ नमो भगवति विष्णुशक्तिं येनाम् ॐ हर हर नय नय पच पच मध मध उत्सादय उत्सादय दूरे कुरु स्वाहा हिमवन्तं गच्छ जीव सह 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 चन्द्रमण्डलगतोऽसि स्वाहा ॐ ह्रीं ह्रां ह्रीं रां विष्णुशक्तये नमः ॐ नमो भगवति विष्णुशक्तिं येनाम् ॐ हर हर नय नय पच पच मध मध उत्सादय उत्सादय दूरे कुरु स्वाहा हिमवन्तं गच्छ जीव सह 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 चन्द्रमण्डलगतोऽसि स्वाहा ॐ शान्ति शान्ति शान्तिः ॐ उद्बोध्य स्वाग्ने प्रतिजागृह्ये नमिष्टापूर्ते सगुं सृजेथामयं च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसि त्वयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुं सुरे विष्णोरराटमसि विष्णो पृष्ठमसि विष्णो श्न्यप्त्रे एस्थो विष्णो स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ शान्ति शान्ति शान्तिः ॐ आतो न इन्द्रक्षुमन्तं चित्रं ग्राभं संग्रभाय महाहस्ती दक्षिणेन विद्माहित्वा आतु विकूर्मिं तु विदेष्णं तु विमघं तु विमात्रमवोभिः न हित्वा आशूरदेवा नमर्ता आसोदित्सन्तम् भीमन्नगां वारयन्ते एतोन्विन्द्रं स्तवामेशानं वस्वस्वराजम् नराधसामर्थिषन्नः प्रस्तोषदुपगासि सच्रवत्सामगीयमानम् अभिराधसा जुगुरत् आनो भरदक्षिणेनाभिसव्येन प्रमृश इन्द्रमानो वसो निर्भाक उपक्रमस्वाभरदृशता धृष्णो जनानाम् अदासोष्टरस्य वेदः इन्द्रय उनुते अस्ति वाजो विप्रेभिः सनित्वः
अस्माभिः सुतं सनु हि सद्योजुवस्ते वाजा अस्मभ्यं विश्वश्चन्द्राः वशैश्च मक्षो जरन्ते ॐ गणानान्त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतान शृण्वन्नोतिभिः सेदसादनं निशुसीदगणपते गणेशुत्वा माहुर्विप्रथमं कवीनां नरते त्वत्क्रियते किञ्चनारे महामर्कं मघवञ्चित्रमर्च अभिख्यानो मघवन्नादमानान् सखे बोधिवसुपते सखीनां रणं कृदिरणकृत्सत्यशुष्मा भक्ते चिदाभजाराये अस्मान् ॐ शान्तिश्शान्तिश्शान्तिः ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः ॐ ईशावास्यमिदगुं सर्वं यत्किञ्च जगत्याञ्जगत् तेन त्यक्तेन भुञ्जीथामाग्रधः कस्य स्विद्धनम् कुर्वन्नेवेह कर्माणि जिजीविषेच्छतगुं समाः एवं त्वयि नान्यथेतोऽस्ति न कर्म लिप्यते नरे असुर्या नामते लोका अन्धेन तमसा वृताः तागस्ते प्रेत्याभिगच्छन्ति ये केचात्महनो जनाः अनेजदेकं मनसो जवीयो नैनद्देवा आप्नुवन् पूर्वमर्षत तद्धावतो न्यानत्येति तिष्ठत्तस्मिन्नपो मातरिष्वा दधाति तदेजति तन्नेजति तद्दूरे तद्वन्तिके तदन्तरस्य सर्वस्य तदु सर्वस्यास्य बाह्यतः यस्तु सर्वाणि भूतान्यात्मन्येवानुपश्यति सर्वभूतेषु चात्मानन्ततो न विजुगुप्सते यस्मिन् सर्वाणि भूतान्यात्मैवाभूद्विजानतः तत्र को मोहः कः शोक एकत्वमनुपश्यतः सपर्यगाच्छुक्रमकायमव्रणमस्नाभिरघुं शुद्धमपापविद्धम् कविर्मनीषे परिभोः स्वयं भूर्याथा तत्यतोऽर्थान् व्यददाच्छाश्वतीभ्यः समाभ्यः अन्धं तमः प्रविशन्ति ये विद्यामुपासते ततो भूय इव ते तमोयौ विद्यायागुम्रताः अन्यदेवाहुर्विद्ययान्यदाहुरविद्यया इति शुश्रुमधीराणां येनस्तद्विचचक्षिरे विद्याञ्चाविद्याञ्च यस्तद्वेदो भयगुंसः अविद्यया मृत्युन्तीत्वा विद्यया मृतमश्नुते अन्धन्तमः प्रविशन्ति ये सम्भूतिमुपासते ततो भूय इव ते तमोय उसम्भूत्यागुम्रताः अन्यदेवाहुस्सम्भवादन्यदाहुरसम्भवात् इति शुश्रुमधीराणां येनस्तद्विचचक्षिरे सम्भूतिं च विनाशं च यस्तद्वेदो भयगुंसः
विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते हिरण्मयेन पात्रेण सत्यस्यापि हितं मुखम् तत्त्वं पोषण्णपावृणु सत्यधर्माय दृष्टये पोषण्णेकर्षे यमसूर्यः प्राजापत्यव्योहरश्मीन् समूहतेजो यत्ते रूपं कल्याणतमन्तत्ते पश्यामि योऽसावसौ पुरुषः सोऽहमस्मि वायुरनिलममृतमथेदं भस्मान्तगुं शरीरम् ॐ क्रतोस्मर कृतगस्मर क्रतोस्मर कृतगस्मर अग्नेनय सुपथा राये अस्मान् विश्वानि देव वयुनानि विद्वान् युयोध्यस्मज्जुहुराणमेनो भूयिष्ठान् ते नम उक्तिं विधेम ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः ॐ हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदा आधारः पृथिवीन्ध्यामुदेमां कस्मै देवाय हविषा विधेम य आत्मदा बलदायस्य विश्व उपासते प्रशिशं यस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम यः प्राणतो निमिषतो महित्वैक इद्राजा जगतो बभूव य ईशे अस्य द्विपदश्च दुष्पदः कस्मै देवाय हविषा विधेम यस्येमे हिमवन्तो महित्वा यस्य समुद्रं रसया सहाहुः यस्येमाः प्रदिशो यस्य बाहू कस्मै देवाय हविषा विधेम ये नद्यौ रुग्रा पृथिवी च दृढा ये न स्वस्तभितये नाकः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा विधेम यं क्रन्दसी अवसातस्तभाने अभ्यैक्षेताम् मनसारे जमाने यत्राधिसूर उदितो विभाति कस्मै देवाय हविषा विधेम आपो हयद्बृहतीर्विश्वमायं गर्भं दधाना जनयन्तीरग्निम् ततो देवानां समावर्तता सुरेकः कस्मै देवाय हविषा विधेम यश्चिदापो महिना पर्यपश्यद्दक्षं दधाना जनयन्तीर्यज्ञम् यो देवेष्वधिदेव एक आसीत् कस्मै देवाय हविषा विधेम मानो हिंसेज्जनिता यः पृथिव्यायो वा दिवं सत्यधर्मा जजाना यश्चापश्चन्द्रा बृहतीर्जजानः कस्मै देवाय हविषा विधेम प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयं स्यामपतयोरयीणाम् ॐ शान्ति शान्ति शान्तिः ॐ
अत्रिणात्वा कृमे हन्मी कण्वेन जमदग्निना विश्वावसोर्ब्रह्मणा हतः कृमीणागुं राजा अप्येषागस्थपतिर्हतः अथो माताथो पिता अथो स्थूरा अथो क्षुद्राः अथो कृष्णा अथो श्वेताः अथो आशातिका हताः श्वेताभिः सह सर्वे हताः आहरावद्य श्रुतस्य हविषो यथा तत्सत्यं यदमुह्यमस्य जम्भयोः आदधामि तथा हि तत् खण्फण्म्रसि ॐ शान्ति शान्ति शान्तिः स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण महीमहिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यम् समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु ॐ शान्ति शान्ति शान्तिः।